विष्णु विष्णुसहस्रनामस्तोत्रं त्रि ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः तदा देवो भगवान् देवगीसुतः अमृतां शूद्भवो बीजम् शक्त्येवगिनन्दनः त्रिसामाहृदयं तस्य शान्त्येव विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यां नमामि ोत्तमं केशवा पादु मे पादौ जिङ्गेनारायणो मम माधवौ मे कडिं पातु गोविन्दो गुह्यमेव नाभिं विष्णुस्तु मे पादु जडरं मधुसूतनः पुरस्त्रिविक्रमापादु हृदयं पादु वामनः श्रीतरा पादु मे कण्ठं ऋषिकेशोमुखं मम पद्मनाभस्तु नयने शिरोदामोदरो मम जपकाले विशेषदासेदात्मरिक्षार्थं सर्वमङ्गलसिद्धये